तेनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं नमः पाणिकात्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यः नमो ऋषिभ्यो मुनिभ्यो गुरुभ्यः। प्रागस्माभिः कः विषयः अधीतः? लक्षणैत्तं भूताख्यानभागवीप्सासु प्रतिपर्यनवः इति सूत्रे कश्चन भाषते वा किम्? लक्षणैत्तं भूताख्यानभागवीप्सासु प्रतिपर्यनवः इति सूत्रे वीप्सायाः उदाहरणं तस्य विवरणं च दृष्टम्। ईषद्विचारः तत्र वर्तते। तं विचारम् अधुना व्याख्याति बालमनोरमाकारः। तदारभ्य अध्येतव्यम्। किं ननु सेचने वृक्षस्य कर्मत्वादेव द्वितीया सिद्धेः किमिह कर्मप्रवचनीयसंज्ञया इत्यतः। रोचकः अयं विचाराः यद्यपि रोचकाः एव भवन्ति, अयमपि कश्चन विचारः। बहोः कालात् अस्माभिः विचारः एव न दृष्टः खलु आगतः। ननु सेचने वृक्षस्य कर्मत्वादेव द्वितीया सिद्धेः किमिह कर्मप्रवचनीयसंज्ञया इत्यतः अत्र इति। गत्युपसर्गसंज्ञापवादः कर्मप्रवचनीयसंज्ञा इत्युक्तम्। अतः अत्र प्रतेः कर्मप्रवचनीयसंज्ञया उपसर्गसंज्ञायाः बाधात् उपसर्गात् सुनोति इति षत्वं न भवति। कर्मप्रवचनीयत्वाभावे तु प्रतेरुपसर्गत्वात् ततः परस्य सिञ्चतेः सस्य षत्वं स्यादित्यर्थः। ननु सेचने वृक्षस्य कर्मत्वादेव वृक्षं प्रति सिञ्चति इति वाक्यं। तत्र प्रति इति नास्ति इति चिन्तयन्तु। सामान्यतया सेचनक्रिया भवति, वृक्षं सिञ्चति। सेचनक्रियायाः व्यापारः वर्तते जलपात्रस्वीकारः, तत्र विद्यमानस्य जलस्य वृक्षस्य अधोभागे निक्षेपणम् इत्येवम् सः व्यापारः। तेन फलं किं भवति? वृक्षस्य आर्द्रीभवनमेव खलु। फलं नाम तदेव खलु आर्द्रीभवनं। सेचनक्रियायां फलम् आर्द्रीभवनं भवति। तत् कुत्र अस्ति? कुत्र वर्तते आर्द्रत्वम्? अवगच्छन्ति वा? धातोः व्यापारः फलम् इति अर्थद्वयं भवति इति स्मरन्ति खलु सर्वे? आर्द्रत्वम् अधुना कुत्र वर्तते? एतेन व्यापारेण निष्पन्नं फलं किं वर्तते? एतेन सेचनक्रियार्थं कश्चन व्यापारः, जलपात्रस्वीकारः, तत्र जलपूरणम्, अनन्तरं तेन तस्य जलस्य वृक्षस्य मूले संस्थापनम् इति एवं व्यापाराः भवन्ति सेचनक्रियायां। तेन किं फलं निष्पन्नम्? एतैः व्यापारैः फलं किं निष्पन्नं? मूले आर्द्रत्वम् एवं। सत्यं दीपा भगिनी, मूले आर्द्रत्वं। तर्हि मूलस्य आर्द्रत्वं मूलः कस्य मूलः? अयं वृक्षस्य एव खलु। अतः आर्द्रत्वं कुत्र वर्तते? आर्द्रत्वरूपफलस्य आश्रयः कः? वृक्षः। एवं हैन्दवी, वृक्षः आर्द्रत्वरूपफलस्य आश्रयः। अतः किं भवति तस्य वृक्षस्य? कर्मसंज्ञा। का संज्ञा भवति वृक्षस्य? कर्मसंज्ञा भवति। कर्मसंज्ञा भवति चेत् कर्मणि द्वितीया।
एवं वृक्षं सिञ्चति अथवा वृक्षं वृक्षं प्रति सिञ्चति इति यत्किञ्चित् वा वाक्यं भवतु तत्र सेचनक्रियानिरूपितकर्मत्वादेव वृक्षस्य कर्मणि द्वितीया प्राप्ता। तर्हि पुनः कर्मप्रवचनीयसंज्ञाम् उक्त्वा प्रति इत्यस्य कर्मप्रवचनीययुक्ते द्वितीया इति द्वितीयायाः विधाने कर्मप्रवचनीयसंज्ञा प्रयोजनकरी इति वक्तुं न शक्यते इति प्रश्नः। ननु सेचने वृक्षस्य कर्मत्वादेव द्वितीया सिद्धेः। सेचनक्रियायां वृक्षः कर्म वर्तते, अतः तत्र द्वितीया सिद्धा। किमिह कर्मप्रवचनीयसंज्ञया? अधुना कर्मप्रवचनीयसंज्ञां किमर्थं पुनः विदधाति लक्षणेत्थं भूताख्यान इति सूत्रेण इति प्रश्नः। अतः आह किम् अत्र इति। अत्र नाम मूले द्रष्टव्यम्। अत्र उपसर्गत्वाभावात् न षत्वम् इति किमर्थम् इयं पङ्क्तिः दीक्षितेन उक्ता इति विषयम् अत्र उपस्थापितवान् कः? बालमनोरमाकारः। सिञ्चति इत्यत्र सकारस्य षत्वाभावः एव अत्र फलम् इति। इदम् अवगतवन्तो वा? अत्र उपसर्गत्वाभावात् न षत्वम् नाम कर्मप्रवचनीयसंज्ञायाः फलम् उपसर्गसंज्ञायाः अभावः, उपसर्गसंज्ञा गतिसंज्ञायाः अप्रवृत्तिः। तेन किं भवति? उपसर्गत्वम् अस्ति चेत् अनन्तरं विद्यमानस्य धातोः सकारस्य षत्वं भवति, तदत्र न भवति। कर्मप्रवचनीयसंज्ञा यदा अस्ति तदा षत्वं न भवति इति। गत्युपसर्गसंज्ञापवादः कर्मप्रवचनीयसंज्ञा इत्युक्तम्। अतः अत्र प्रतेः कर्मप्रवचनीयसंज्ञया उपसर्गसंज्ञायाः बाधात् उपसर्गात् सुनोति इति षत्वं न भवति। गत्युपसर्गसंज्ञापवादः कर्मप्रवचनीयसंज्ञा इत्युक्तम्। अत्र गतिसंज्ञापवादः उपसर्गसंज्ञापवादश्च वर्तते कर्मप्रवचनीयसंज्ञा। कर्मप्रवचनीयसंज्ञया उपसर्गसंज्ञायाः बाधः गतिसंज्ञायाः बाधः। तेन किं भवति? प्रतेः कर्मप्रवचनीयसंज्ञया उपसर्गसंज्ञायाः बाधात्। प्रति इत्यस्य कर्मप्रवचनीयसंज्ञा अस्ति इति कारणेन उपसर्गसंज्ञा न भवति। उपसर्गसंज्ञा न भवति चेत् किम्? उपसर्गे यदि इन् प्रत्याहारवर्णः कवर्गवर्णः अस्ति, अनन्तरं सुनोति सवति इति केचन धातवः उक्ताः, ते धातवः यदि तत्र वर्तन्ते तर्हि तेषु धातुषु विद्यमानस्य सकारस्य षकारादेशः भवति इति प्रयोजनं वर्तते। कदा? यदि प्रति इत्यस्य उपसर्गसंज्ञा अस्ति तदा अनन्तरं विद्यमानस्य सिञ्चति इत्यत्र तिङन्तस्य सकारस्य षत्वादेशः षत्वं प्राप्नोति। केन? उपसर्गात् सुनोति इत्यादिना सूत्रेण किं भवति? सकारस्य षत्वं प्राप्नोति। कदा? यदि प्रति इत्यस्य उपसर्गसंज्ञा अस्ति। अधुना उपसर्गसंज्ञा एव नास्ति। कुतः? तस्य कर्मप्रवचनीयसंज्ञा अस्ति इति कारणेन। अतः षत्वं न भवति। कर्मप्रवचनीयत्वाभावे तु प्रतेः उपसर्गत्वात् ततः परस्य सिञ्चतेः सस्य षत्वं स्यात् इत्यर्थः। तदेव पुनः विवृणोति। कर्मप्रवचनीयत्वाभावे तु यदा कर्मप्रवचनीयत्वं न भवति, कर्मप्रवचनीयसंज्ञा यदा न भवति तदा प्रतेः उपसर्गत्वात् प्रति इत्यस्य उपसर्गसंज्ञा, कर्मप्रवचनीयसंज्ञा नास्ति चेत् प्रति अस्य तु उपसर्गसंज्ञा भवत्येव। उपसर्गसंज्ञा भवति चेत् ततः परस्य सिञ्चतेः सस्य षत्वं स्यात्। सिञ्चति इति सकारस्य षकारादेशः भवति इति। भाष्ये तु किमर्थमिदमुच्यते? कर्मत्वादेव द्वितीया सिद्ध्यति, उपसर्गसंज्ञा निवृत्तिस्तु न प्रयोजनम्। भाष्ये यदुक्तं तदत्र बोधयति। किमर्थमिदमुच्यते? कर्मत्वादेव द्वितीया सिद्ध्यति। इदम् अत्र कर्मप्रवचनीयसंज्ञा किमर्थमुच्यते? कर्मत्वादेव द्वितीया सिद्ध्यति।
कर्मप्रवचनीयसंज्ञां द्वितीयार्थं वदामि इति वदेत् भवान्, परन्तु कर्मप्रवचनीयसंज्ञां विहाय विनापि तस्याः अभावेपि द्वितीया तु कर्मत्वादेव सिद्धा। अतः इदं किमर्थम् उच्यते इति। उपसर्गसंज्ञानिवृत्तिस्तु न प्रयोजनम्। उपसर्गसंज्ञानिवर्तनाय इदं कर्मप्रवचनीयसंज्ञा उक्ता इति वक्तुं न शक्यते। कुतः? क्रियायोगाभावेन तदप्रसक्तेः इत्याक्षिप्य द्वितीयार्थमेव एतत् कर्मप्रवचनीयसंज्ञाविधानम् इत्युक्तम्। किमुक्तं? क्रियायोगाभावेन उपसर्गसंज्ञा कदा भवति? क्रियायोगः अस्ति चेत् उपसर्गसंज्ञा भवति। अत्र तु क्रियायाः योगः एव नास्ति, केवलं प्रति इति पृथक् वर्तते, सिञ्चति इति अन्यः अस्ति, तेन अस्य कश्चन सम्बन्धः एव नास्ति। अतः उपसर्गसंज्ञा तु क्रियायोगे एव भवति, क्रियायोगः एव नास्ति तर्हि उपसर्गसंज्ञा एव न भवति। उपसर्गसंज्ञा एव न भवति चेत् तस्य बाधः कथं क्रियते कर्मप्रवचनीयसंज्ञया? अतः अत्र उपसर्गसंज्ञाबाधार्थं कर्मप्रवचनीयसंज्ञा विधानम् इति न वक्तव्यं। किमर्थं? क्रियायोगाभावात् इति वदति। क्रियायोगाभावेन तदप्रसक्तेः, कस्याः अप्रसक्तिः? उपसर्गसंज्ञायाः अप्रसक्तिः इत्याक्षिप्य द्वितीयार्थमेव एतत् इत्याक्षिप्य, अर्थात् एषः सिद्धान्तः न, आक्षेपः कृतः। क्रियायोगे एव उपसर्गसंज्ञा, क्रियायोगाभावे उपसर्गसंज्ञाभावः, उपसर्गसंज्ञाभावे कर्मप्रवचनीयसंज्ञा तां बाधते इति असङ्गतम् इत्याक्षिप्य अनन्तरं किं वदति समाधानं? द्वितीयार्थमेव एतत्। द्वितीयार्थमेव नाम द्वितीयाविभक्तिविधानार्थमेव इदं सूत्रमारब्धम् अथवा इदं विधानम्। द्वितीयार्थमेव, द्वितीयाविभक्तिविधानार्थमेव एतत् कर्मप्रवचनीयसंज्ञाविधानम् इत्युक्तम्। वृक्षस्य सेचने कर्मत्वेपि तदविवक्षायां सम्बन्धविवक्षायां षष्ठीं बाधितुम् इदं कर्मप्रवचनीयत्वविधानं। किञ्च वृक्षस्य सेचने कर्मत्वेपि प्रथमतः प्रतिद्योत्यसम्बन्धे अन्वयेन अन्तरङ्गत्वात् तन्निमित्तषष्ठीबाधनार्थम् इदम्। वृक्षं वृक्षं प्रति पक्षिणः आसते इत्यादौ अकर्मकधातुयोगे अधिकरणादिसंज्ञानिरासार्थञ्च इदम् इति भाष्याशयः इति शब्देन्दुशेखरे मञ्जूषायां च स्पष्टम्। किं वदति अत्र? द्वितीयार्थमेव एतत्, द्वितीयाविभक्तिविधानाय एव कर्मप्रवचनीयसंज्ञाविधानम् इति उक्तम्। कथम् इति निरूपयति अधुना। एताः पङ्क्तयः शेखरे नाम लघुशब्देन्दुशेखरे विद्यमानाः, मञ्जूषा नाम लघुमञ्जूषा। उभयोः ग्रन्थयोः कर्ता एकः एव, नागेशभट्टः। तत्र उभयत्रापि लघुशब्देन्दुशेखरे कारकप्रकरणे, मञ्जूषायां सुबद्धवादे च द्वितीयार्थनिरूपणे एते विषयाः वर्तन्ते। तान् अत्र प्रस्तौति बालमनोरमाकारः। वृक्षस्य सेचने कर्मत्वेपि, वृक्षस्य सेचनक्रियां प्रति कर्मत्वं, सेचनक्रियायां वृक्षस्य कर्मत्वम् अस्ति, तस्य अविवक्षा, कर्मणः अविवक्षा। यथा अग्रे वयं पठिष्यामः षष्ठीशेषे इति सूत्रे, शेषः नाम उक्तादन्यः इति। उक्तादन्यः नाम द्वितीयादयः विभक्तयः एतेषु अर्थेषु भवन्ति इति उक्ताः। तदितरत्र शेषे अर्थे षष्ठी भवति। तत्र शेषत्वं नाम स्वस्वामिभावादिसम्बन्धः इति, कर्मादीनाम् अविवक्षा इति च बोधयति मूले एव। अवयवीभावसम्बन्धः, जन्यजनकभावसम्बन्धः, स्वस्वामिभावसम्बन्धः, एवं सामान्यसम्बन्धाः, पुनः क्रियाकारकसम्बन्धः। क्रियाकारकसम्बन्धः नाम क्रियया द्रव्यस्य विद्यमानः सम्बन्धः केवलं, तत्र सम्बन्धस्य विशिष्य नामधेयं न वदति। इदं पूर्वमपि उक्तं मया।
मातुः स्मरति इति तत्र भवतां प्रश्नाः अपि आसन् प्रायः स्मरन्ति मातरं स्मरति मातुः स्मरति इति तथा अत्रापि कर्मत्वेपि तदविवक्षायां सम्बन्धविवक्षायां सेचनक्रियायां यद्यपि वृक्षस्य कर्मत्वं वर्तते परन्तु कर्मत्व अविवक्षा कर्मणः विवक्षा न क्रियते किं करोति सम्बन्धविवक्षा कर्मणः अविवक्षायां क्रियाकारकयोः मध्ये केवलं सामान्यः सम्बन्धः अस्ति सम्बन्धमात्रविवक्षायां षष्ठी प्राप्नोति षष्ठीं बाधितुम् इदं कर्मप्रवचनीयत्वविधानं षष्ठीया प्राप्ता कर्मणः विवक्षायां तां बाधित्वा द्वितीया प्राप्तये अधुनापि स्पष्टतया नास्ति पश्यामि सन्देशं पुनः पश्यामि अत्र षष्ठीं बाधितुम् इदं कर्मप्रवचनीयत्वविधानं षष्ठीं बाधितुम् इदं कर्मप्रवचनीयत्वविधानं नाम षष्ठी विभक्तिः प्राप्ता कर्मणः अविवक्षायां सम्बन्धमात्रविवक्षायां षष्ठी प्राप्ता षष्ठीं बाधित्वा अत्र कर्मप्रवचनीयसंज्ञां वदति कर्मप्रवचनीय निरूप्य कर्मप्रवचनीयताम् आश्रित्य द्वितीया विभक्तिर्भवति इति किञ्च वृक्षस्य सेचने कर्मत्वेपि प्रथमतः प्रतिद्योत्यसम्बन्धे अन्वयेन अन्तरङ्गत्वात् तन्निमित्तषष्ठीबाधनार्थमिदम् पुनः अन्यत् किं वदति वृक्षस्य सेचनक्रियायां कर्मत्वेन सम्बन्धः परन्तु प्रथमतः आरम्भात् प्रतिद्योत्यसम्बन्धे नाम प्रति इति कर्मप्रवचनीयसंज्ञाविशिष्टेन यः सम्बन्धः उक्तः तस्मिन् सम्बन्धे वृक्षस्य अन्वयः अस्ति तेन अन्वयेन आदौ प्रति इत्यत्र सम्बन्धः इति कृत्वा तत्र सम्बन्धः यः वर्तते प्रतिवृक्ष अनयोः सः अन्तरङ्गः तं निरूप्य अन्तरङ्गत्वात् तन्निमित्ता षष्ठी तं सम्बन्धं निमित्तीकृत्य या षष्ठी प्राप्ता तस्याः षष्ट्याः बाधनार्थमिदं कर्मप्रवचनीयसंज्ञा विधानम् इत्यर्थः वृक्षं वृक्षं प्रतिपक्षिणः आसते इत्यादौ अकर्मकधातुयोगे अधिकरणादिसंज्ञानिरासार्थञ्च इदम् इति भाष्याश्रयः वृक्षं वृक्षं प्रतिपक्षिणः आसते एतावता वृक्षं वृक्षं प्रति सिञ्चति इति वाक्ये तु सेचनक्रियायां कर्मत्वं सम्भवति किमर्थं सः धातुः सकर्मकः अतः वृक्षस्य कर्मत्वं सम्भवति परन्तु अकर्मकाः धातवः ये वर्तन्ते अकर्मकानां धातूनां प्रयोगे तु अकर्मकाः धातवः ये सन्ति तेषां प्रयोगे तु कर्मत्वं न सिद्ध्यते एवं खलु अकर्मकाः धातवः प्रयुक्ताः यदि तत्र तु कर्मत्वं वक्तुम् अशक्यम् इति कृत्वा किं भवति तत्र कर्मसंज्ञा एव न भवति कर्मसंज्ञायाः अभावे द्वितीया विभक्तिरेव न प्राप्नोति तादृशेषु स्थलेषु कर्मप्रवचनीयसंज्ञां निरूप्य द्वितीयायाः प्रयोजनं दृश्यते इति कृत्वा कर्मप्रवचनीयसंज्ञाविधानं सार्थकम् इति बोधयति उदाहरणं वदति वृक्षं वृक्षं प्रति पक्षिणः आसते आस्ते आसाते आसते आस इति धातुः एषः अकर्मकः विद्यमानार्थकः एषः अकर्मकः धातुः अतः अत्र वृक्षस्य कर्मसंज्ञा भवति इति वक्तुमेव न शक्यते कर्मसंज्ञा एव न भवति चेत् द्वितीया विभक्तिरपि न प्राप्नोति अतः अत्र वृक्षस्य कर्मप्रवचनीयुक्ते द्वितीया इति द्वितीया विधानं प्रयोजनं कदा प्रति इत्यस्य कर्मप्रवचनीयसंज्ञा विधाने इति समाधानं शब्देन्दुशेखरे मञ्जूषायां च स्पष्टम् वृक्षं वृक्षं प्रतिपक्षिणः आसते इत्यादौ अकर्मकधातुयोगे
अकर्मकधातवः ये सन्ति तेषां प्रयोगे अधिकरणादिसंज्ञा निरासार्थं च इदम् अधिकरणादिसंज्ञाः नाम यत्र यत्र याः याः संज्ञाः प्राप्ताः तासां संज्ञानां बाधनार्थम् इदं नाम कर्मप्रवचनीयसंज्ञाविधानम् इति भाष्याशयः इति शब्देन्दुशेखरे मञ्जूषायां च स्पष्टम् इति बोधयति। एतावता सर्वैः इदम् अवगतं वा? किञ्चित् एकः प्रश्नः अस्ति। वृक्षं परिषिञ्चति मूर्धन्यषकारः अस्ति चेत् तत्र वृक्षस्य कर्मत्वं वर्तते। वृक्षं वृक्षं परिषिञ्चति दन्तसकारः अस्ति चेत् तत्र वीप्सायाम् अस्ति इत्यस्मात् कर्मप्रवचनीयसंज्ञा तेन क्षत्वं न स्यात्। तथैव वृक्षं प्रति सिञ्चति नाम यदि लक्षणत्वेन उच्यते तत्रापि कर्मप्रवचनीयसंज्ञा भवति, तेनापि क्षत्वं न भवति। अस्तु अस्तु, धन्यवादः। सुमति, भवत्याः मातुः स्मरति इत्यत्र इतोपि स्पष्टता नास्ति इति वा? किमपि नास्ति, तत्र वयम् अन्यस्यां भाषायां तथा चिन्तयामश्चेत् वस्तुतः तद् अवगन्तुं क्लेशाय भवेत्। यतोहि अन्यासु प्रादेशिकभाषासु एवं षष्ट्याः कर्मादीनाम् अविवक्षायां विधानं न दृश्यते। अतः तत्र कथं संस्कृते एवम् इति चेत् संस्कृते तादृशः व्यवहारः षष्ट्या बोध्यते। संस्कृतभाषायाः विशेषः सः तस्मिन् विषये, यथा प्रादेशिकभाषासु अपि केषुचित् स्थलेषु विशेषः अन्यस्याः भाषायाः दृश्यते। अन्यस्याः भाषायाः नाम तत्र पञ्चमी, अन्यस्याः भाषायाः अपेक्षया कस्याञ्चिदन्यस्यां भाषायां विशेषः क्वचित् उपलक्ष्यते, सः विशेषः तस्याः भाषायाः स्वकीयः भवति। वाचो विच्छित्ति इति वदन्ति खलु, इडियम्। तथा अत्र संस्कृते अपि कर्म करण सम्प्रदान अपादीन इत्यादीनाम् अविवक्षायां केवलसम्बन्धमात्रविवक्षायां षष्ट्याः प्रयोगः लोके व्यवहारे शिष्टव्यवहारे च प्रसिद्धः। अतः तद्दृष्ट्वा एवं व्यवहारः। तत्र अर्थः कथं बोधनीयः इति चेत् यथा मातरं स्मरति मातृकर्मक स्मरणानुकूलव्यापारः इति अर्थः, तथा मातुः स्मरति इत्यस्य मातृसम्बन्धस्मरणम् इति केवलं तावानेव अर्थः। अवगतो वा अधुना? अनन्तरं अपरः प्रश्नः वर्तते, क्षम्यताम्, अपरो प्रश्नः वर्तते। तत्र परम् उदाहरणमस्ति अत्र पुस्तके, किमिति एकनिमिषं, मामनुस्यात् इति। को अर्थः तस्य? मामनुस्यात् मां परिस्यात् इति। तद् इतोपि न पठितं वा अस्माभिः? अनुस्यात् अपि स्यात्, कुत्र अनु इति पूर्वं दृष्टं वा, अथवा कौमुद्यां नास्ति वा? न, काशिकायां माम् अनुस्यात् मां परिस्यात्। तत्र सन्दर्भवशात् अर्थः कः विवक्षितः, लक्षणार्थः विवक्षितो वा अथवा इत्थं भूताख्यानं वा भागार्थो वा। माम् अनुस्यात् नाम एवं वयं, अथवा द्वितीया अपि अस्ति तत्र, माम् अनुस्यात् इति खलु उक्तम्? माम् अनुस्यात् मां परिस्यात्, लक्षणार्थो वा? कुत्र अस्ति अथवा एवं प्रश्नः सन्दर्भवशात् तत्र ज्ञापकत्वेन यदि उक्तं तर्हि मां अहं ज्ञापकत्वेन अस्मि तस्य सत्तायाम् इति अर्थः। अवगतं वा? यदि लक्षणार्थः अथवा इत्थं भूताख्यानम्, इत्थं प्रकारं कञ्चित् प्रकारं प्राप्तवान् इति खलु अर्थः तत्र। तत्रापि यथा
मां प्राप्तवान् एव इति तादृशः अपि अर्थः, सन्दर्भवशात् तादृशः अर्थः अपि शक्येत। अत्र तु भागे दत्तमस्ति। तदेव पूर्वम् उक्तं खलु, भागः अपि तस्य अर्थः भवितुमर्हति इति। सन्दर्भः कः, प्रश्नः कः, विषयः कः इति। अतः एव अनुस्यान् नाम तत्र भागार्थः अपि भवितुमर्हति वा इति पूर्वमुक्तं। मम अनुस्यात् इति अस्ति वा, माम् अनुस्यात् इति वा इति। तदेव तर्हि अन्यः कश्चन भागत्वेन अस्ति इति। तस्य स्वामी अहम्, तथा तस्य स्वामी अहमस्मि, सः मम सेवको वा अन्यत् किञ्चित् मदीयं वा तद्वस्तु इति माम् अनुस्यान्नाम। अनन्तरं येषु किं परिषिञ्चति, येषु नाम एतेषु अर्थेषु इति खलु वदति। केषु अर्थेषु? लक्षण इत्थं भूताख्यान भाग वीप्सा। येषु अर्थेषु एतेषां केषां प्रति परि अनु एतेषां कर्म प्रवचनीयम् इति नामधेयम् इति खलु वदति। एतेभ्यः भिन्नाः यदि अर्थाः अथवा एते अर्थाः तत्र न सन्ति तर्हि कर्मप्रवचनीयसंज्ञा न भवति। तदत्र बोधयति। येषु किं लक्षणेत्थं भूताख्यानभागवीप्सासु इति किमर्थम् इत्यर्थः। लक्षणार्थे इत्थं भूताख्याने भागे वीप्सायां च एतेषां कर्मप्रवचनीयसंज्ञा इति किमर्थम् इत्यर्थः। परिषिञ्चति अग्निम् इत्यादि शेषः। परिषिञ्चति अग्निम् अत्र लक्षणाद्यभावात् कर्मप्रवचनीयत्वाभावे उपसर्गात् सुनोति इति षत्वमिति भावः। अग्निं परिषिञ्चति इति अत्र प्रयोगः। परि इति लक्षणार्थे वा इत्थं भूताख्याने वा वीप्सायां वा भागार्थे वा नास्ति, अतः तस्य कर्मप्रवचनीयसंज्ञा न भवति। न भवति चेत् उपसर्गसंज्ञा तु अस्ति एव। अतः सिञ्च इत्यत्र सकारस्य मूर्धन्यादेशः, तेन परिषिञ्चति इति निष्पन्नम्। अनन्तरम् अभिरभागे पूर्वसूत्रेणैव सम्बन्धः अस्यापि कश्चन विशेषः। कः? अभागे। भागवर्जिते अर्थे अभि इत्यस्य कर्मप्रवचनीयसंज्ञा। भागवर्जितः नाम भागवर्जितः अन्यः अर्थः। कः? लक्षण इत्थं भूताख्यान वीप्सा। एतेषु त्रिषु चत्वारः अर्थाः पूर्वम् उक्ताः। एतेषु चतुर्षु अपि अर्थेषु अभि इत्यस्य कर्मप्रवचनीयसंज्ञा न भवति। चतुर्षु अपि त्रिषु एव भवति भागं विहाय। अतः पृथग् वदति अभागे। भागवर्जिते अर्थे अभि इत्यस्य कर्मप्रवचनीयसंज्ञा इति। भागवर्जितः अर्थः नाम लक्षण इत्थं भूताख्यान वीप्सा। एतेषु त्रिषु हरिमभिवर्तते। भक्तः हरिमभि देवं देवम् अभिषिञ्चति। अभागे किं? यदत्र ममाभिष्यात् तद्दीयताम्। हरिमभिवर्तते इति लक्षणार्थे अभि, अतः तस्य कर्मप्रवचनीयसंज्ञा। कर्मप्रवचनीययुक्ते द्वितीया इति द्वितीया विभक्तिः, तेन हरिमभिवर्तते इति। भक्तः हरिमभि, अत्र इत्थं भूताख्यानं वर्तते। देवं देवम् अभिषिञ्चति। अभि इति अत्र वीप्सायां वर्तते। एवञ्च सर्वत्र कर्मप्रवचनीयसंज्ञा कर्मप्रवचनीययुक्ते द्वितीया च। अभागे किं? यदत्र मम अभिष्यात् तद्दीयताम्। अभिष्यान् मम भागः यः वर्तते तन्मह्यं दीयताम् इति प्रयोगः, अर्थः सः। अत्र अभिस्याद् इति भागार्थद्योतकः अभि इति। तेन तस्य कर्मप्रवचनीयसंज्ञा न भवति। कर्मप्रवचनीयसंज्ञा एव न भवति चेत् द्वितीयापि न, षष्ठी भवति। सम्बन्धसामान्ये षष्ठी भवति इति।
एतस्य व्याख्यां पश्यामः। अभिरभागे लक्षणादौ इति आदिना इत्थम्भूताख्यानवीप्सायोः सङ्ग्रहः। आदिना आदिना नाम लक्षणादीना लक्षण आदि इति शब्देन लक्षण इत्थम्भूताख्यानवीप्सा एतेषां सङ्ग्रहः। लक्षणे उदाहरति हरिमभिवर्तते जयः क्व इति प्रश्ने इदम् उत्तरं। पश्यतु, अतः एव यत्किञ्चित् वाक्यं दृष्टं तस्य सन्दर्भः कः इति ज्ञेयः, अन्यथा एकस्य बहवः अर्थाः सन्ति इति हेतोः कस्मिन् अर्थे सः प्रयुक्तः इति न ज्ञायेत। स्पष्टम्? अतः एव सन्दर्भः कः इति सर्वदा व्याख्यायां वयं द्रष्टुं शक्नुमः। केषुचित् सन्दर्भेषु यथा वृक्षं प्रति विद्योतते विद्युत् इति वाक्यं दत्तं, विद्युत् कुत्र विद्योतते इति प्रश्ने इदं समाधानम् इति वदति। तथा अत्रापि हरिमभिवर्तते इति वाक्यम्, अतः पूर्वं यः प्रश्नः आसीत् अनुस्यादिति सन्दर्भः कः इति द्रष्टव्यः। तथा हरिमभिवर्तते जयः क्व इति प्रश्ने इदमुत्तरम्। एकस्यैव शब्दस्य अनेके अर्थाः सन्ति चेत् तदा अर्थः कथं निर्णेयः इति कश्चन प्रश्नः आर्थिकग्रन्थेषु, आर्थिकग्रन्थाः नाम अर्थविचारः, अर्थ नाम अत्र धनमिति न शब्दार्थः। पश्यन्तु, शब्दार्थ इति विषये एव अधुना उपस्थापयितुं शक्यं। कथम्? अर्थ इति शब्दस्य प्रयोजनमिति अपि वर्तते, एवं धनमित्यपि अर्थः अस्ति, शब्दार्थः इत्यपि वर्तते। किमर्थम् इति प्रयोगः यदि क्रियते, किं प्रयोजनम् इति अर्थशब्दस्य तत्र प्रयोजनम् अर्थः। धनार्थम् इति वदति चेत् धनप्रयोजनम् इति तत्र अर्थशब्दस्य प्रयोगः, अर्थशब्दस्य प्रयोजनमर्थः इति ज्ञायते। यदि अर्थ इति शब्दः शब्देन प्रयुक्तः शब्दार्थः इति वदति तर्हि तत्र अर्थशब्दः शब्दस्य बोधकः, पदार्थबोधकः इति वयं ज्ञातुं शक्नुमः। एवम् एकस्य शब्दस्य बहवः अर्थाः सन्ति चेत् कः अर्थः अधुना उच्यते इति वक्तुं संयोगो विप्रयोगश्च साहचर्यं विरोधिता अर्थः प्रकरणं लिङ्गं शब्दस्यान्यस्य सन्निधिः इति एवं प्रकारेण हेतवः तत्र उक्ताः। एकस्यैव शब्दस्य अनेके अर्थाः सन्ति चेत् अस्मिन् प्रसङ्गे अस्य शब्दस्य कः अर्थः इति निर्णयाय कदाचित् समीपे विद्यमानं पदं कारणं भवति, कदाचित् प्रसङ्गः कारणं भवति, कदाचित् षत्वं षकारादेशः कारणं भवति, कदाचित् स्वरः कारणं भवति। एवम् एकः एव शब्दः, तस्य बहवः अर्थाः, कः अर्थः अधुना उच्यते इति निर्णयाय बहवः तत्र सहायकाः वर्तन्ते। तथा अत्रापि प्रकरणं सहायकं भवति। अवगतं वा? यदि षत्वं वयं पश्यामः तर्हि तत्र लक्षणार्थो वा इत्थम्भूताख्यानं वा भागार्थो वा वीप्सा वा नास्ति, परिषिञ्चति इति प्रयोगः कृतः। अत्र षकारेण वयं ज्ञातुं शक्नुमः परि इति एतेषु चतुर्षु अपि अर्थेषु नास्ति इति। अवगतं? तथा अन्यदेकम् उदाहरणं पश्यामः। स्वरस्य उदाहरणं कर्ता इति एकः एव शब्दः। कर्ता इति एकः तृजन्तः, कर्ता इति एकः तृन् प्रत्ययान्तः। तृच् तृण् इति एतौ उभावपि प्रत्ययौ स्तः कृत्प्रत्ययौ। तृच् प्रत्ययेन वा तृन् प्रत्ययेन वा निष्पन्नं रूपं समानं भवति कर्तृ इति, परन्तु अर्थे भेदः अस्ति। कर्तृ नाम तृजन्तश्चेत् यः करोति सः कर्ता इति, तृन् प्रत्ययान्तश्चेत् यस्य स्वभावः एव सर्वदा कार्यकरणम्, अथवा सः तस्मिन् कार्ये निपुणः, अथवा तस्य धर्मः कार्यकरणम् इति तच्छील तद्धर्म तत्साधुकारी एतेषु त्रिष्वपि अर्थेषु तृन् इति प्रत्ययः विहितः पाणिनिना। एवम् अधुना प्रयुक्तस्य अस्य ऋकारान्तस्य कर्तृ इति शब्दस्य करोति इत्यर्थो वा करणशीलः करणधर्मः इति एवं विशिष्टार्थो वा कथं निर्णयं कुर्मः इति चेत् स्वरेण।
यदि तृच् प्रत्ययान्तः तर्हि चकार इत्संज्ञकः इति कृत्वा कर्तृ इति अन्तोदात्तः भवति। कर्तृ इति कीदृशः भवति? अन्तोदात्तः भवति। यदि तृन् प्रत्ययान्तः तृन् नकार इत्संज्ञकः तर्हि आद्युदात्तः भवति। इति आद्युदात्तः यदि तस्य शब्दस्य अयमर्थः, यदि अन्तोदात्तः तर्हि तस्य शब्दस्य अयमर्थः। यद्यपि समानः एव दृश्यते परन्तु अर्थे भेदः स्वरेण ज्ञातः। एवं साहचर्येण प्रसङ्गेन एतत् सर्वमपि किमर्थम् उक्तं नाम यत्किञ्चित् वाक्यं वा यः कश्चन शब्दो वा अनेकार्थविशिष्टः दृष्टः तर्हि तत्र तस्य शब्दस्य अर्थः कथं निर्णेयः इति कश्चन विचारः वर्तते। अतः एव हरिमभिवर्तते इति वाक्ये अभि कस्मिन् अर्थे अस्ति इति निर्णेतुं प्रसङ्गं बोधयति जयः क्वा इति। जयः क्वा इति प्रश्नः। कुत्र जयः? यत्र हरिः तत्र जयः इति बोधयितुं हरिमभिजयः, हरिमभिवर्तते जयः इति यत्र हरिः तत्र जयः इत्यपि कश्चन प्रकारः बोधनाय। एवमपि कश्चन प्रकारः हरिम् अभिजयः इति वदामश्चेत् संस्कृतस्य सौन्दर्यं नाम यथा प्रयोगः जहाँ हरि है वहाँ जय है इति वयं हिंदी भाषायां वा आन्ध्रभाषायां वा अन्यासु प्रादेशिकभाषासु तद् वक्तुं शक्नुमः। परन्तु जयः हरिमभिवर्तते इति अन्यासु भाषासु प्रायः न सम्भवेत्। तादृशः प्रयोगः केवलं संस्कृते अर्हति। केवलम् इति सर्वदा वक्तुं न शक्यते यद्यपि, यतोहि मया सर्वाः भाषाः न ज्ञायन्ते। अतः याः न ज्ञायन्ते तासु भाषासु यद्यपि एवं भावप्रकटनं स्यात्, संस्कृते अपि एवं भावप्रकटनं वर्तते। किं? हरिमभिवर्तते, यत्र हरिः तत्र जयः योग्यं, हरिमभिजयः वर्तते इति संस्कृतस्य संस्कृतत्वं। तत्र अभि इति कर्मप्रवचनीयसंज्ञा प्रयोगेन, अव्ययानां प्रयोगेन, पुनश्च कारके याः विभक्तयः अस्माभिः विशिष्टेषु प्रसङ्गेषु वीक्ष्यन्ते अथवा अधीयन्ते तेषां प्रयोगेन च भाषायाः ईषत् दार्ढ्यं, इडियम् इति वदन्ति खलु, तस्य यः स्वभावः वर्तते सः स्वभावः तथा भवति। हरिमभिवर्तते इति प्रयोगेन हरिम् अभि जयः वर्तते। तत्र हरिः जये ज्ञापकं वर्तते। किं? हरिः यत्र अस्ति जयः तत्र भवति इति जयस्य प्राप्तौ हरिः लक्षणम् इति एतस्य अर्थः। जयः क्व इति प्रश्ने इदमुत्तरं लक्ष्यभावः अभिद्योत्यः द्वितीयार्थः। हरिलक्ष्यः जयः, जयः इति लक्षण हरिम् उपलक्ष्य जयः वर्तते। तत्र जयप्राप्तौ हरिः लक्षणम् इति। यथा देवदत्तस्य गृहं कुत्र इति चेत् काकवत् देवदत्तगृहम् इति काकवत् लक्षणं वर्तते देवदत्तगृह निर्णये, तथा जयस्य निर्णये अथवा जयस्य प्राप्ति ज्ञाने हरिः लक्षणं वर्तते। भक्तः हरिमभि इत्थं भूताख्याने उदाहरणमिदं विषयतासम्बन्धः अभिद्योत्यः द्वितीयार्थः इति। पूर्वं पठितं यथा तथैव हरिविषयकभक्तिमान् इति तस्य अर्थः। वीप्सायाम् उदाहरति देवं देवम् अभिसिञ्चति, कात्स्यसम्बन्धात्मिका व्याप्ति द्वितीयार्थः अभिद्योत्यश्च कृत्स्नं देवम् अभिसिञ्चति षत्वाभावादि पूर्ववत्। कृत्स्नं देवम् अभिसिञ्चति, एकैकम् अभिसिञ्चति इति अर्थः। अत्र अभि इति वीप्सार्थे, अतः कर्मप्रवचनीयसंज्ञा तेन कर्मप्रवचनीययुक्ते द्वितीया उपसर्गसंज्ञायाः अभावात् षत्वाभावश्च। अनन्तरं यदत्र इत्यारभ्य पुनः वयं
अनन्तरं पठामः। अत्र समापयामः।